गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्यमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः, व्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षम् त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। श्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम्। अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् दक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समर्थात्। त्वं
पतये नमः प्रमथ पतये नमस्तेस्तु लंबोदराय कदंताय विघ्ननाशिने शिवसुताय श्री अथर्वशीर्षयोधीते सब्रह्म भूयाय कल्पते ससर्वतः सुखमेधते ससर्वविघ्नैर्न बाध्यते सपञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदं अथर्वशीर्षं अशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यम् काममधीते तं तमनेन साधये अनेन गणपतिम् अभिषिञ्चति स वाग्मी भवति चतुर्थामनश्नन् जपति स विद्यावान् भवति इति अथर्वणवाक्यं ब्रह्माद्यावरणं विद्या न बिभेति कदाचने यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स फलमवाप्नोति यः सा च समिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधो वाचक्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते
प्रमुच्यते महापापात् प्रमुच्यते ससर्वविद् भवति य एवं वेद इत्युपनिषद् ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ भद्रं कर्णेभि शृणुयाम देवाः भद्रं पश्चिमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेमद्देवहितम् ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ